प्रीत्या दैत्यस्तवतनु महाप्रेक्षणात् सर्वथापि त्वामाराध्यन्नजितरचयन् अञ्जलिं सञ्जगाद मत्तः किं ते समविलषितं विप्रसूनो वद त्वं त्यक्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णो प्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमिता प्रार्थयामासि तत्त्वं सर्वं देहीति तु निगदिते कस्य हास्यं न वा स्यात् विश्वेश्वं मां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुने यालपत्वां सदृप्यन् यस्मादर्पातृपदपरिपूर्त्यक्ष्मः क्षेपवादान् बन्धं चासावगमद तदर्हो पीगाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते धातुकामेऽथतोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणार्थं मामादेयं हरिरयमिति व्यक्तमेव बभाषे याचज्ञेवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशक्तोऽपि दैत्य विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रार्पयत्तोय पूर्वं निःसन्देहं दितिकुलपदौ त्वय्यशेषार्पणं दत् व्यातन्वाने मुमुचुरुषय सामरापुष्पवर्षम् दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृतधवली कृत्य विश्वाण्डपाण्डम् त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डीतो ये रसि च तपुनात् व्यज्जलं विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते खेचरैरुत्सवेऽस्मिन् भेरिं निह्नन् भुवनमचर जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिमृते भर्तुरारब्धयुद्धा देवोपेतैर्भवदनुच्चुरैर्सङ्गदा भङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्राकृता स्म किं वो युद्धैरिति बलिगिरा ते तपातालमापो पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादी तार्दीर्येकं दिशमम पदं किं न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवित्वा दर्पोचित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैर्लोकस्ते स्तोत्रिजिविजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तं विप्रै सन्तानितमखवर पाहि वातालयेश पुराहयग्रीवमहासुरेण षष्ठान्तरान्तोद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखाधृतेशो वेदेष्वधित्स किल मत्स्यरूपं सत्यव्रतस्य द्रमिलादिभर्तुर्नदीजले तर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यता कश्चन बालमीन क्षिप्तं जले त्वां चकितं विलोक्य निन्येऽम्बुपा त्रेण मुनिस्वगेहं स्वल्पैरहो भिक्कलशीं च कूपं वापीं सरश्चानशिषे विभो त्वं योगप्रभावाद्भवदाज्ञयैव नीतस्ततस्त्वं मुनिनापयोधिं पृष्टो मुनो कल्पति दुक्षुमेनं सप्ताहमास्वेति वदन्नयासि प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्र
सप्तर्षिभिः सार्धमपारवारिण्युत्कूर्णमानशरणं ययौ त्वां धरां तदा देशकरीमवाप्ता नैरूपिणी मारुरुहुस्तदा ते तत्कम्पकम्पेषु च तेषु भूयस्त्वमम्बुदेराविरभूर्महीयान् यशाकृतिं द्योजनलक्ष्य दीर्घां दधानमुच्चैस्तर तेजसं त्वां निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वतुङ्गशृङ्गे तरिणीं बबन्धु आकृष्टनौकौ मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं वरं चोपदिशन्नचारी कल्पावधौ सप्त मुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपं तं वैवस्वताख्यं मनुमादधान क्रोधादयग्रीवमभितृतोभु स्वतुङ्गशृङ्गक्षतवक्षसं तं निपात्य दैत्यं निगमान् गृहीत्वा विरिञ्चये प्रीतरिते ददान प्रभञ्जनागारपते प्रपाय वैवस्वताख्यमनुपुत्रनभागजातन् आभागनामकनरेन्द्रसुतोऽम्बरीश सप्तार्णवावृतमयी दयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमना सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिराद् अभृता प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रवितारसहस्रधारं सद्वादशी व्रतमथो भवदर्चनार्थं वर्षं ददौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतीं वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिं तत्रातपारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुं वृतश्च स नृपेण परार्दिशीलो मन्दं जगाम यमुनां नियमान् विधास्यन् राज्ञोतपारणमुहूर्ते समाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदत दिव्यदृशाभिजानन् क्षिप्यन् क्रुदो धृतजटो विततान् कृत्यां कृत्यां च तामसिधरां भुवनं दहन्तीम् अग्रे विवीक्ष नृपतिर्न पदाच्च कम्पे त्वद्भक्तपादमभिवीक्ष सुदर्शनं ते कृत्यानलं शलभयन्मुनिमन्वदावीम् धावन्न शेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घ्य तिथिजपास्त शर्वं ययौ स च भवन्तमवन्दतैव भूयो भवन् निलयमेत्य मुनिं नमन्तं प्रोचे भवानहमृषेणनुभक्तदास ज्ञानं तपश्च विनयान्वितमेव मान्यं याहम्बरीशपदमेव भजेदि भूमन् तावत् समेत्य मुनिना स गृहीतपादो राजापसृत्य भवदस्त्रमसावनौषेत् चक्रे गते मुनिरदात् अखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन् राजा प्रतीक्ष मुनिमेकसमामनाश्वान् सम्भोज्य साधुतं ऋषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समापवनेशपाय गीर्वाणैरर्त्यमानो दशमुखनिधनं कोसले स्पृश्य शृङ्गे पुत्री यामिष्टिमिष्ट्वा ददुषि दशरथक्ष्माव्रते पायसाग्र्यं तद्भुक्त्या तत्पुरन्द्रीष्वपितिसृषु समं जातगर्भासु जातो रामस्त्वं लक्ष्मणेन स्वयमत भरतेनापि शत्रुघ्ननाम्ना कोदण्डी कौशिकस्य क्रतुवरमवितुं लक्ष्मणेनानुयातो यातो भूस्तात वाचा मुनिकथितमनुद्वन्द्वशान्ताद्वखेद दृढां त्राणाय बाणैर्मुनिवचनबलाताटकां पाटयित्वा लब्ध्वा स्मादस्त्रजालं मुनिवनमगमो देवसिद्धाश्रमाख्यम्
मारीचन्द्रावयित्वा मखशिरसि शरैरन्यरक्षांसि निघ्नन् कल्यां कुर्वन्नहल्यां पतिपदरजसा प्राप्य वैदेहगेहम् बिन्दानश्चान्द्रचूडं धनुरवनिसुताम् इन्दिरामेव लब्ध्वा राज्यं प्रातिष्ठतास्त्वं त्रिभिरपि च समा भ्रातृवीरैः सदारैः आरुन्धानेरुशान्ते मृगुकुलतिलके सङ्क्रमय्य स्वतेजो याते यातोऽस्य योद्यां सुखमिह निवसन् कान्तया कान्तमूर्ते शत्रुघ्नेनैकदातो गतवति भरते मातुलस्यादिवासं तातारब्धोऽभिषेकस्तव किल विहत केकयाधीशपुत्र्या तातोक्त्या यातु कामो वनमनुजवधू संयुतश्चापदार पौराणारुद्यमार्गे गुहनिलय गतस्त्वं जटाचीरधारी नावासन्तीर्य गङ्गामधिपद विपुनस्त्वं भरद्वाजमारान् नत्वा तद्वाक्यहेतोरतिसुखमवस चित्रकूटे गिरीन्द्रे श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखात् स्वर्गयातं स्वदातं तप्तो दत्त्वाम्बु तस्मै निदधित भरते पादुकामेदिनीं च अत्रिं नत्वा तगत्वा वनमति विपुलं दण्डकं चण्डकायं हत्वा दैत्यं विराधं सुगतिमकलय चारुभोषारभङ्गे नत्वागस्त्यं समस्ता शरणिकरसपत्राकृतं तापसेभ्य प्रत्यश्रौषी प्रियैषी तदनु च मुनिना वैष्णवे देव्य चापे ब्रह्मास्त्रे चापि दत्ते पतिपितृसुहृदं वीक्ष्य भूयो जटायुं मोदा कोदा तटान्ते परिरमसि पुरा पञ्चवट्यामधूट्या प्राप्ताया शूर्पणख्या मदनचलधृते प्रर्थनैर्निस्सहात्मा तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासाम् दृष्ट्वैनामृष्टचित्तं करमभिपतितं दूषणं च त्रिमूर्धं व्याहिंसेराशरानव्ययुतसमधिकां तक्षणादक्षतोष्माम् सोदर्या प्रोक्तवार्ता विवशदशमुख इष्टमारीच माया सारङ्गं सारसाक्षा स्पृहितमनुगत प्रावदीर्बाणघातम् तन्माया क्रन्दनिर्यापित भवदनुजं रावणस्तामहर्षि तेनार्थोऽपि त्वमन्त किमपि मुदमदा सर्वदोपायलाभा भूयस्तन्वीं विचन्वन्हरदशमुखस्त्वद्वधू मद्वदेने त्यक्त्वा याते जटायौ दिवमत सुहृद प्रातनो प्रेतकार्यम् गृह्णानं तं कबन्धं जघनितशबरीं प्रेक्षपम्पातटे त्वं सम्प्राप्तो वातसूनं वृषमुदितमना पाहि वातालयेश सुग्रीवमैत्रीं तदनु हनुमता दुन्दुभे कायमुच्चै क्षिप्त्वाङ्गुष्ठेन भूयो लुलुवितयुगपत्पत्रिणा सप्तसादान् हत्वा सुग्रीवघातो द्यतमटुलबलं वालिनं व्याजभृत्या वर्षावेलामनैषेर्विरहतरलितस्त्वं मतङ्गाश्रमान्ते सुग्रीवेणानुजोक्त्या सभयमभियत व्यूहिता वाहिनीं तां रक्षाणा वीक्षदेक्षो द्रुतमददयिता मार्गणायामनम्राम् सन्देशं चाङ्गुलीयं पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे ममार्गे कपिभिरपि तदा त्वत्प्रिया सप्रयासै त्वद्वार्ता कर्णनोद्य गरुदुरुजव सम्पाति सम्पाति वाक्य प्रोतीर्णार्नोद
निरन्तर्नगरि जनकजां वीक्ष दत्त्वाङ्गुलीयम् प्रक्षुद्योद्यानमक्षक्षपणचरणर सोडबन्धोदशास्यं दृष्ट्वा प्लुष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते त्वं सुग्रीवाङ्गदादि प्रबलकपिचमु चक्रविक्रान्तभूमि चक्रोऽभिक्रम्यपारे जलदि निशिचरेन्द्रानुजा श्रीयमाण तत्प्रोक्तां शत्रुवार्तां रहसि निशमयन् प्रार्थना पार्थ्य रोष प्रासाग्नेयास्त्र तेजस्त्रसदुदधि गिरा लब्धवान् मध्यमार्गम् ईशैरा शान्तरूपार्तगिरिनिकरे सेतुमाधाप्य यातु न्यामद्यदं श्रानखशिखरिशिला सालशस्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रजेत्र वेगानागास्त्रबद्ध पतगपतिगरुन्मारुतैर्मोचितो सौमित्रिस्त्वत्र शक्ति प्रहृतिगलद स्वर्वात जानीत शैल ग्राणात् प्राणानुपेतो व्यकृणुत कुसृति श्लाघिनं मेघनादम् मायाक्षोभेषु वैभीषणवचनहृतस्तम्भन कुम्भकर्णं सम्प्राप्तं कम्पितोर्वीतलमखिल चमु भक्षिणं व्यक्षिणोस्त्वम् गृह्णञ्जम्भारि सम्प्रेषितरथकवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य बिन्दन् गलततिमबला अग्निशुद्धां प्रगृह्णन् देवश्रेणीवरो जीवितसमरमृतै अक्षतैरुष्यसङ्गै लङ्काभर्त्रा च साकं निजनगरमगा सप्रियपुष्पकेण प्रीतो दिव्याभिषैकैरयुतसमधिकान् वत्सरान् परिहरं सीर्मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीमभ्यहासि शत्रुघ्नेनार्दयित्वा लवणनिशिचरं प्रार्दय शूद्रपाशं तावद्वाल्मीकिगेहे कृतवसतिरुप सूत सीतासुतौ ते वाल्मीकेस्त्वत्सुतोत्कपितमधुरकृते प्राज्ञया यज्ञवाटे सीतां त्वय्याप्तु कामे क्षितिमविशदसौ त्वं च कालार्थितो भू हेतौ सौमित्रिगादि स्वयमदसरयु मग्ननिःशेषभृत्यै साकं नाकं प्रयातो निजपदमगमो देव वैकुण्ठमाद्यम् सोऽयं मर्त्यावतारस्तव खलु नियतं मर्त्यशिक्षार्थमेवं विश्लेषार्थैर्निरागस्त्यजनमपि भवेत् कामधर्मातिसक्त्या नो चेत् स्वात्मानुभूते क्वनु तव मनसो विक्रिया चक्रपाणे सत्त्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनो व्याधितापान् अत्रे पुत्रतया पुरा त्वमनसूयायां हि दत्ताभिदो जातशिष्यनिबन्धतन्द्रितमना स्वस्त्यश्चरन् कान्तया दृष्टो भक्ततमेन हे हयमहि पालेन तस्मै वरान् अष्टैश्वर्यमुखान् प्रदाय दधित स्वेनैव चान्ते वदम् सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रा न तं ब्रह्मद्वेषि तदाखिलं नृपकुलं हन्तुं च भूमेर्भरम् सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेष्वरज पित्रोरधा सम्मदम् लब्धां नायगणश्चतुर्दशमया गन्धर्वराजे
मनासक्तां किल मातरं प्रतिपितु क्रोधाकुलस्याज्ञया तातज्ञातिगसोदरैः सममिमं चित्वा तशान्तार्पितस्तेषां जीवनयोगमापितवरं माता च ते दाद्वरान् पित्रा मातृमुदे सवारितविय धेनोर्निजादाश्रमान् प्रस्थायात भृगोर्गिरा हिमगिरा वाराद्य गौरीपतिं लब्ध्वा तत्परशं तदुक्तदनुदच्छेदी महास्राधिकं प्राप्तो मित्रमथा कृतव्रणमुनिं प्राप्यागमस्वाश्रमम् आखेटोपगतोऽर्जुनसुरगवि सम्प्राप्तसम्पत्कणैस्त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाच पुनः गां क्रेतुं सचिवं न्ययुङ्क्तकुधिया तेनापि रुन्धन्मुनि प्राणक्षेपसरोषगोहत चमु चक्रेण वत्सोरतः शुक्रो जीवितात वाक्यचलित क्रोधोत सख्या समं बिभ्रद्यात महोदरोपनिहितं चापं कुठारं शरान् आरूढ सह वाह यंत्रकरतं माहिष्मती माविशन् वाग्भिर्वत्समदाशु शिक्षितिपतौ संप्रास्तुता संगरम् पुत्राणामयुतेन सप्तदशभिश्चाक्षौहिणीभिर्महा सेनानीभिरनेकमित्रनिवहैर्व्याजम्बिता योधन सद्यस्त्वत्ककुठारबाणविदलन्निःशेषसैन्योत्करो भीतिप्रद्रुतनष्टशिष्टतनयस्त्वामापतध्येहय लीलावारितनर्मदा जलवलल्लङ्केशगर्वापः श्रीमद्बाहुसहस्रमुक्तबहुशस्त्रहस्रं निरुन्दन् नमो चक्रे त्वय्यत वैष्णवेऽपि विफले भूत्वा हरिं त्वां मुदा ध्यायन्तं क्षित सर्वदोषमवधि सोगात् परं ते पदम् भूयोमर्षित हे हयात्मजगणैस्ताते हते रेणुकाम् आघ्नानां हृदयं निरीक्ष बहुशो घोरां प्रतिज्ञां वहन् ध्यानानीतरतायुधस्त्वमकृता विप्रद्रुह क्षत्रियान् दिक्चक्रेषु कुठारयन् विशिखयन् निःक्षत्रिया मेधिनी तातो जीवनकृन्द्रपालककुलं त्रिसप्त कृत्वो जयन् सन्तर्प्यात समन्त पञ्चकमः रक्तर्यदौघे पित्रोन् यज्ञेक्ष्मामपि काश्यपादिषु दशन् साल्वेन युध्यन् पुनः कृष्णो मम निहनिष्यतीति शमितो युद्धात् कुमारैर्भवान् न्यस्यास्त्राणि महेन्द्रभूभृतितपस्तन्वन् पुनर् र्जिता गोकर्णावधि सागरेण धरणी दृष्ट्वार्दितस्तापसै ध्याते श्वासधृतानलास्त्रचकितं सिन्धुं सृभक्षेपणात् उत्सार्यो धृतकेरलो भृगुपते वातेश संरक्षमाम् सान्द्रानन्दतनो हरे ननुपुरा दैवासुरे सङ्गरे त्वत्कृत्ता अपि कर्मशेषवशतो एतेन याता गतिं तेषां भूतलजन्मनां दितिभुवा भारेण दूरार्दिता भूमि प्राप विरिञ्चमाश्रितपदं देवैः पुरैवागतैः हा हा दुर्जन भूरि भारमथितां पातो निधौ पातुकाम् एतां पालय हन्त मे विवशतां सम्प्रेच्छ देवानिमान् इत्यादि प्रचुर प्रलाप विवशा आलोक्य धाता महीं देवानां वदनानि वीक्ष परितो दद्यौ भवन्तं हरे ऊचे चाम्बुज भूरमूनै सुर सत्यं धरित्र्या वचो नन्वस्या भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपति स
सर्वे शर्वपुरःसरा वयमिदो कत्वा पयोवारिधिं नत्वा तं स्तुमहे जवारिति ययोस्साकं तवा केतनम् ते मुग्धानिलशालिदुग्धजलदे स्थिरं गता सङ्गता यावत्त्वत्पदचिन्तनैकमनसस्तावत् सपाथो जभो त्वद्वाचं हृदये निशम्य सकलान् आनन्दयन्नूचिवान् आख्यातः परमात्मना स्वयमहं वाक्यं तदा कर्ण्यतां जाने दीनदशामहं दिविशदा भूमि ैस्तक्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवा वृष्णिकुले भवन्तु कलया देवाङ्गनाष्टावना मत्सेवार्थमिति त्वदीयवचनं पाथो जभूरुचिवान् श्रुत्वा कर्णरसायनं तव वच सर्वेषु निर्वापित स्वान्तेष्वीश गतेषु तावक कृपा पीयूषतृप्तात्मसु विख्याते मथुरापुरे किल भवत् सानिध्य पुण्योत्तरे धन्यां देवकनन्दनी मुदवहत् राजा सशूरात्मजा बुद्ध्वाः वसितौ ददीय सहज कंसोत सम्मानयन्नेदौ सूततया गत पथिरते व्योमोथया त्वद्गिरा अस्या स्वामतिदुष्टमष्टमसुतो हन्तेति हन्तेरत सन्त्रासा स तु हन्तुमन्तिकगता तन्वीं कृपाणीमदा गृह्णानश्चिकुरेषु तां खलमति शौरैश्चिरं सान्त्वनैर्नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोतयातो गृहान् आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरे कदा तावत्त्वन्मनसैव नारदमुनि प्रोचे स भोजेश्वरं यूयं नन्वसुरासुराश्च यदवो जानासि किं न प्रभो मायावी सहरिर्भवद्वधकृते भावी सुरप्रार्थनात् इत्याकर्ण्य यदूनदूधुनदसौ शौरेश्च सूनूनहन् प्राप्ते सप्तमगर्भतामहिपदं त्वत्प्रेरणान्मायया नीते माधवरोहिणे त्वमपि भोस्सच्चित्सुखैकात्मका देवक्याजकरं विविशित विभो संस्तूयमानः सुरैः सत्त्वं कृष्णविधूय रोगपटलें भक्तिं परां देहि मे आनन्दरूप भगवन्नैतेऽवतारे प्राप्ते प्रदीप्त भवदङ्ग निरीयमाणै कान्तिव्रजैरिव घना घनमण्डलैर्द्याम् आवृण्वती विरुचे किल वर्षवेदा आशासु शीतलतरासु पयोदतोयैर् आशासि ताप्तिविवशे शुच सज्जनेषु नैषाकरोदयविदौ निशिमध्यमाया क्लेशापहस्रिजलतां त्वमिहाविरासि नारायण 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 बाल्यस्पृशापि वपुषा ददुषा विभूते उद्यत्किरीटकनकाङ्गदहारभासा शङ्कारिवारिजगदा परिभासितेन मेघासितेन परिलेसितसूदिगेः वक्षःसले सुखनिलीन विलासि लक्ष्मी अन्दाक्षलक्षितकटाक्षविमोक्षभेदै तन्मन्दिरस्य खलकं सकृतामलक्ष्मी उन्मार्जयन्निव विरेजित वासुदेव शौर्यस्तु धीरमुनिमण्डलचेतसोऽपि दूरस्थितं वपुरुदीक्ष निजेक्षणाभ्याम् आनन्दबाष्पपुलकोद्गमगद्गदार्द्रस्तुष्टावदृष्टिमकरन्दरसम्भवन्तं देवप्र
ಪ್ರಸೀದ ಪರಪುರುಷತಾಪವಲ್ಲಿ ನಿರ್ಲೋನಿ ದಾತ್ರ ಸಮನೇತ್ರ ಕಲಾವಿಲಾಸಿನ್ ಖೇದಾನಪ ಕುರು ಕೃಪಾ ಗುರುಭಿಕ್ಕಟಾಕ್ಷೈ ಇತ್ಯಾದಿ ತೇನ ಮುನಿ ತೇನ ಚಿರಂ ನುದೋಭು ಮಾತ್ರಾಕ್ಷ ನೇತ್ರ ಸಲೀಲಾ ಸ್ತೃತ ಗಾತ್ರ ವಲ್ಯ ಸ್ತೋತ್ರೈರಭಿಷ್ಟುತ ಗುಣ ಕರುಣಾಲಯಸ್ತಂ ಪ್ರಾಚೀನ ಜನ್ಮ ಯುಗಲಂ ಪ್ರತಿಬೋಧ್ಯ ತಾಭ್ಯ ಮಾತುರ್ಗಿರಾದರಿತ ಮಾನುಷ ಬಾಲವೇಷಂ ತ್ವತ್ಪ್ರೇರಿತಸ್ತದನುನಂದ ತನೂಜಯಾತೆ ವ್ಯತ್ಯಾಸಮಾರಚಯಿತುಂ ಸಹಿ ಶೂರಸೂನು ತ್ವಾಮಹಸ್ತಯೋರದಿತಚಿತ್ತ ವಿದಾರ್ಯಮಾರ್ಯೈ ಅಂಬೋರುಹಸ್ತಫಲಹಂಸ ಕಿಶೋರರಮ್ಯಂ ಜಾತಃ ತದಾ ಪಶುಪಸದ್ಮನಿಯೋಗನಿದ್ರಾ ನಿದ್ರಾವಿಮುದ್ರಿತಮಥಾ ಕೃತ ಪೌರಲೋಕಂ ತ್ವತ್ಪ್ರೇರಣಾತ್ ಕಿಮಿವ ಚಿತ್ರಮಚೇತನೈರ್ಯ ದ್ವಾರೈ ಸ್ವಯಂ ವ್ಯಘಟಿ ಸಂಘಟಿತೈ ಸುಗಾಢಂ ಶೇಷೇಣ ಭೂರಿ ಫಣಿವಾರಿತವಾರಿಣಾತ್ ಸ್ವೈರಂ ಪ್ರದರ್ಶಿತ ಪಥೋ ಮಣಿದೀಪಿತೇನ ತ್ವಂ ಧಾರಯನ್ ಸಖಲು ಧನ್ಯ ತಮ ಪ್ರದಸ್ತೆ ಸೋಯಂ ತ್ವಮೀಶ ಮಮ ನಾಶಯ ರೋಗ ವೇಗಾನ್ ಭವಂದಮಯಮುದ್ವಹನ್ಯದುಕುಲೋದ್ವಹೋ ನಿಸ್ಸರನ್ ದದರ್ಶ ಗಗನೋಚಲ ಜಲವರಾಂ ಕಲಿಂದಾತ್ಮಜ ಅಹೋ ಸಲಿಲ ಸಂಚಯ ಸ ಪುನರೈಂದ್ರ ಜಾಲೋದಿತೋ ಜಲೌಘ ಇವ ತಕ್ಷಣಾತ್ ಪ್ರಪದಮೇಯತಾ ಮಾಯಯೌ ಪ್ರಸುಪ್ತ ಪಶುಪಾಲಿಕಾಂ ನಿಭೃತ ಮಾರುದದ್ಬಾಲಿಕಾಂ ಅಪಾವೃತ ಕವಾಟಿಕಾಂ ಪಶುಪವಾಟಿಕಾಮಾವಿಷತ್ ಭವಂತಮಯಮರ್ಪಯನ್ ಪ್ರಸವತಲ್ಪಕೇತತ್ಪದಾತ್ ವಹನ್ ಕಪಟ ಕನ್ಯಕಾಂ ಸಪುರಮಾಗತೋ ವೇಗತ ತತಸ್ತ್ವದನುಜಾರವ ಕ್ಷಪಿತ ನಿದ್ರ ವೇಗದ್ರವತ್ ಭಟೋತ್ಕರ ನಿವೇದಿತ ಪ್ರಸವ ವಾರ್ತಯೈವಾರ್ತಿಮಾನ್ ವಿಮುಕ್ತ ಚಿಕುರೋತ್ಕರ ತ್ವರಿತಮಾಪ ತನ್ಭೋಜರಾಟ್ ಅತುಷ್ಟ ಇವ ದೃಷ್ಟವಾನ್ ಭಗಿನಿ ಕಾಕರೆ ಕನ್ಯಕಾಂ ಧ್ರುವಂ ಕಪಟಶಾಲಿನೋ ಮಧುಹರಸ್ಯ ಮಾಯಾ ಭವೇತ್ ಅಸಾವಿತಿ ಕಿಶೋರಿಕಾಂ ಭಗಿನಿ ಕಾಕರಾಲಿಂಗಿತಾಂ ದ್ವಿಪೋನಲಿನಿಕಾಂತರಾ ದಿವಮೃಣಾಲಿಕಾಮಾಕ್ಷಿಪನ್ ಅಯಂ ತ್ವದನುಜಾಮಜಾಂ ಉಪಲಪಟ್ಟಕೇ ಪಿಷ್ಟವಾನ್ ತಥೋ ಭವದುಪಾಸಕೋ ಝಟಿತಿ ಮೃತ್ಯುಪಾಶಾದಿವ ಪ್ರಮುಚ್ಯತರಸೈವ ಸಾ ಸಮಧಿರೂಢರೂಪಾಂತರಾ ಅಧಸನಮಜಗ್ಮುಷಿ ವಿಕಸದಷ್ಟ ಬಾಹು ಸ್ಫುರನ್ ಮಹಾಯುಧ ಮಹೋಗತಾ ಕಿಲ ವಿಹಾಯ ಸಾಬ್ದಿದ್ಯುತೆ ನಿಶಂಸತರಕಂಸತೆ ಕಿಮು ಮಯಾ ವಿನಿಷ್ಪಿಷ್ಟಯ ಬಭೂವ ಭವದಂತಕ ಕ್ವಚನ ಚಿಂತ್ಯತಾಂ ತೇ ಹಿತಂ ಇತಿ ತ್ವದನುಜಾ ವಿಭೋ ಖಲಮುದೀರ್ಯತಂ ಜಗ್ಮುಷಿ ಮರುತ್ಕಣಪಣಾಯಿತ ಭುವಿ ಚ ಮಂದಿರಾಣ್ಯೇಯುಷಿ ಪ್ರಗೇ ಪುನರಗಾತ್ಮಜ ವಚನ ಮೀರಿತಾ ಭೂಭುಜ ಪ್ರಲಂಬಬ ಕಪೂತನ ಪ್ರಮುಖ ದಾನ ವಾಮಾನಿನ ಭವನ್ ನಿಧನ ಕಾಮ್ಯಯ ಜಗತಿ ಬಭ್ರಮುರ್ನಿರ್ಭಯ ಕುಮಾರಕ ವಿಮಾರಕ ಕಿಮಿವ ದುಷ್ಕರಂ ನಿಷ್ಕೃಪೈ ತದಪಶುಪ ಮಂದಿರೆ ತ್ವಯಿ ಮುಕುಂದ ನಂದ ಪ್ರಿಯ ಪ್ರಸೂತಿ ಶಯನೇಶಯೇ ರುದತಿ ಕಿಂಚಿದಂಚತ್ಪದೇ ವಿಬುಧ್ಯ ವನಿತಾ ಜನೈ ಸ್ತನಯ ಸಂಭವೇ ಘೋಷಿತೆ ಮುದಾ ಕಿಮು ವದಾಮ್ಯಹೋ ಸಕಲ ಮಾಕುಲಂ ಗೋಕುಲಂ ಅಹೋ ಖಲು ಯಶೋದಯ ನವಕಲಾಯ ಚೇತೋಹರಂ ಭವಂತಮಲಮಂತಿಕೆ ಪ್ರಥಮಮಾಪಿ ಭಂತ್ಯಾದೃಶ ಪುನಸ್ತನ ಭರಂ ನಿಜಂ ಸಪದಿ ಪಾಯಯಂತ್ಯಾ ಮುದಾ ಮನೋಹರ ತನುಸ್ಪೃಶ ಜಗತಿ ಪುಣ್ಯವಂತೋಜಿತ ಭವತ್ಕುಶಲ ಕಾಮ್ಯಯ ಸಖಲು ನಂದ ಗೋಪಸ್ತದ ಪ್ರಮೋದ ಭರ ಸಂಕುಲೋ ದ್ವಿಜಕುಲಾಯ ಕಿನ್ನಾ ದದಾತ್ ತಥೈವ ಪಶುಪಾಲಕ ಕಿಮುನ ಮಂಗಲಂ ತೇ ನಿದೆ ಜಗತ್ರದಯ ಮಂಗಲ ತ್ವಮಿಹ ಪಾಹಿ ಮಾಮಯಾತ್
तदनुनन्दममन्दशुभास्पदं नृपपुरीं करदानकृते गतं समवलोक्य जगाद भवत्पिता विदितकं स सहाय जनोद्यम अयि सखे तव बालक जन्म मां सुखयतेऽद्य निजात्मज जन्मवत् इति भवत्पितृत्रां व्रजनायके समधिरूप्य शशंस तमादरात् इह च सन्ध्यनिमित्तशतानि ते कटकसीम्नि ततो लघुगम्यताम् इति च तत्त्वच सा व्रजनायको भवदपाय भियादृतमाययौ अवसरे खलु तत्र च काचन व्रजपदे मधुराकृतिरङ्गना तरलषट्पदलालितकुन्तला कपटपोतकते निकटं गता सपदि सारथबालकचेतना निशिचरान्वयजा किल पूतना व्रजवधूष्विह केयमिति क्षणं विमृशतीषु भवन्तमुपाददे ललितभावविलासरतात्मभिर्युवतिभिः प्रतिरोद्धुमपारिता स्तनमसौ भवनान्तनिषेदुषी प्रददुषी भवते कपटात्मने समधिरुह्य तडङ्गमशङ्कितस्तवमत बालकलोपनरोषित महदिवाम्रफलं कुचमण्डलं प्रतिचुचूषित दुर्विषदूषितम् असुभिरेव समं दयति त्वयि स्तनमसौ स्तनितोपमनिस्वना निरपतद्भयदायि निजं वपो प्रतिगता प्रविसार्य भुजावुभौ भयदघोषणभीषणविग्रह श्रवणदर्शनमोहितवल्लवे व्रजपदे तदुरस्थलखेलनं ननुभवन्तमगृह्णद गोपिका भुवनमङ्गलनामभिरेव ते युवतिभिर्बहुधा कृतरक्षणं त्वमैवातनिकेतननाथ मामगदयन् कुरुतावकसेवकम्।